दर्शकाः सर्वे स्वस्वप्रयासे स्वस्वक्षेत्रे च भवन्ति रताः। नाम नेतारः, चिकित्सकाः, शिक्षकाः, लेखकाः, अन्ये च तत्तत् क्षेत्रीयाः स्वप्रयासैः सर्वदा देशोन्नत्यै प्रयत्नरताः भवन्ति एव। एतेषु एव अन्यतमा अस्ति एका विदुषी, या हि अद्वैत वेदान्तमाश्रित्य भाष्यं लिखितवती, योगविषये शोधकार्यं कृतवती, अपि च बहुषु विश्वविद्यालयेषु विविधासु आयोजित सभासु परिषत्सु संस्कृत दक्षतां प्रस्तुतवती। सा एव काकली घोषाख्या हि संस्कृताचार्या, त्रिज्या प्रभागान्तर्गतं भजते विशेषातिथित्वम्। प्रियाः दर्शकाः, अद्य अस्माभिः साकं संवादार्थम् उपस्थिता अस्ति जादवपुर विश्वविद्यालयस्य प्राध्यापिका प्रोफेसर काकोली घोषः। महोदय, भवत्याः हार्दं स्वागतं करोमि, नमस्करोमि। नमो। महोदय, पश्चिम बंगाल प्रदेश संबद्धे संस्कृताध्ययनाध्यापनादि विषये, तस्य इतिहास विषये, नाम तत्रत्ये परंपरा विषये अहं ज्ञातुम् इच्छामि। बंगदेश तथा पश्चिम बंग एकदा वेदांत नव्यन्यायचर्याया अन्यतम पीठस्थानम् एव आसीत् भारतवर्षस्य इति सर्वेषामेव विदितम्। विगत शतकस्य अन्तिमेषु कतिपयेषु दशकेषु संस्कृत अध्ययने सम्यक् उत्साहः न दृष्टः। सामान्यतः विद्यालयेषु संस्कृत अध्यापने सम्यक् प्रयत्नः अद्यत्वेपि न क्रियते। अस्मिन् शतकेपि सम्प्रति स्नातकस्तरे स्नातकोत्तरस्तरे च संस्कृत इति विषयस्य चयने सम्यक् उत्साहः आग्रहश्च दरीदृश्यते इति सत्यं, परन्तु स यथा छात्र गवेषक वृत्तिभोगाय यथा च सार्वकारिक अध्यापन वृत्तिलाभाय दृश्यते, न तथा संस्कृत शास्त्रस्य ज्ञानाय इति मन्यामहे। परन्तु एतदपि नूनं स्वीकार्यं यत् बहवः एव आंतरिका प्रयासाः अपि परिलक्ष्यन्ते। अधुना बंगदेशेपि संस्कृतस्य संस्कृतशास्त्राणां च यथायथं रक्षणार्थं प्रसारार्थं वा कलिकाता नगर्याम् अस्ति संस्कृत विश्वविद्यालय। तत्र एक चतुष्पाठी विभागोऽपि वर्तते। तस्य शाखा काचित् वर्तते नवद्वीप नगरेऽपि। तत्रापि वेदांत न्याय नव्यन्याय चर्या अधुनापि दरीदृश्यते। हुगली जिलायां काचित् यादव चतुष्पाठी वर्तते, तत्रापि शास्त्रीय विषयाणाम् अध्ययनं भवति अद्यत्वेपि। महोदय, शंकराचार्यः अद्वैत वेदान्तस्य प्रतिष्ठापकः प्रवर्तकः इति प्रसिद्धमेव। किं ततः पूर्वं वेदादिग्रन्थेषु अस्य सिद्धान्तस्य वर्णनं विद्यते वा? शंकराचार्य अद्वैत वेदान्तस्य प्रतिष्ठापकः प्रवर्तकश्च इति न संशयावकाशः। परम् एतदपि तु अस्माकं स्मरणीयं यत् शंकराचार्य पादानं परमगुरुभिः गौडपादाचार्यैः कृता माण्डुक्यकारिका एव अधुना प्राप्तेषु अद्वैत वेदांत तत्व प्रतिपादकेषु ग्रंथेषु प्राचीनतमा। अथर्ववेदीय माण्डुक्य उपनिषदम् आश्रित्य तैः कृता इयं कारिका। प्रधानासु उपनिषत्सु माण्डुक्य उपनिषदि एव अद्वैत वेदांत भावनाया बीजं स्पष्टतया उपलभ्यते। ऋग्वेदीय दार्शनिक सूक्तेषु विशेषतः वाक्सूक्ते अद्वैत सिद्धान्तस्य बीजं सम्यक्तया निहितम् एव। आचार्य शंकरस्य पूर्वसूरिभिः भर्तृहरिभिः कृते शब्द ब्रह्माद्वैतवाद प्रतिपादके वाक्यपदीय ग्रंथेऽपि अद्वैत सिद्धान्तस्य सूत्रम् उपलभ्यते एव। महोदय, भगवतः शंकराचार्येण ब्रह्मसूत्रस्य उपरि भाष्यं लिखितमस्ति। तत्र तस्मिन् भाष्ये सर्वाधिकम् आकर्षकं सुन्दरं विषयवस्तु किमस्ति? भवती केन विषयेण सर्वाधिका आकृष्टा जाता? शंकराचार्य प्रणीते ब्रह्मसूत्र भाष्ये शंकराचार्यस्य मौलिकम् अवदानम् अवश्यमेव अध्यास भाष्यम्। तस्मिन् आचार्याणां प्रेक्षण प्रतिभाया उपस्थापन कौशलस्य यः प्रकाश जायते दृश्यते तत् सर्वथा आकर्षणं करोति एव। तस्मिन् विषये इतोपि किं विशिष्टं वर्तते? तत् अध्यास भाष्यं समग्र शारीरक मीमांसा भाष्यस्य उपद्घात स्वरूपमेव।
तत्र अद्वैत वेदान्तस्य मूलतत्त्वमेव उपन्यस्तम्। तत एव अध्यास भाष्यमेव श्रेष्ठम् अवदानं शङ्कराचार्यस्य इति मन्यामहे। अस्तु, अद्वैत वेदान्तस्य वर्तमान परिप्रेक्ष्ये महत्त्वं कथं प्रतिपादयति भवती? ब्रह्म सत्यं जगन्मिथ्या जीव ब्रह्मैव नापर इत्येव अद्वैत वेदान्तस्य मूलसूत्रम्। आम्। परिदृश्यमानम् इदं जगत् परिदृश्यमानम् इदं सर्वमेव जगत्पादवाच्यम्। अस्मिन् एकविंश शतके प्रत्येकमेव जागतिक उपादानस्य उपकरणस्य प्रयुक्ते सामाजिक मूल्यबोधस्य मिथ्यात्वम् इति क्षणिकत्वं क्षणस्थायित्वं केवलं तात्कालिक अस्तित्व मात्रत्वम् एव अधिकतरं स्पष्टतया निरन्तरमेव अनुभूयते अस्माभिः। अद्वैत वेदान्ते यत् सम्यक्तया सूत्रितं प्राग् एव एकस्मिन् परमे तत्त्वे एव सर्वमिदं मिथ्या जातम् अध्यारोपितम् इति सामान्य बोधादेव वयं सर्वे सत्यान्वेषणं कुर्याव। आधुनिक विज्ञानचर्याया बहूनि उपादानानि अपि अद्वैत वेदान्ते उपलभ्यते। कलिकातायां किञ्चित् प्रतिष्ठानं वर्तते, Academy of Research for Cultivation of Indian Sciences। तत्र तस्मिन् प्रतिष्ठाने एतत् जातीयकानि शोधकार्याणि प्रचलन्ति। द्वितीयतः जीव ब्रह्मैव नापर इति सिद्धान्त सर्वेषु मनुष्येषु आत्मश्रद्धाया उद्बोधने मंत्रस्वरूप भवेत् सर्वेषु एव युगेषु सर्वेषु च देशेषु एव। अतः अद्वैत वेदान्तस्य प्रासंगिकता सर्वदा एव वर्तते इति मन्ये। इत्युक्ते आध्यात्मिक जीवने प्रवेशार्थम् अद्वैत वेदान्तस्य महत्ता वर्तते। आध्यात्मिक जीवनेपि वर्तते, अस्मदीय प्रात्यहिक जीवनचर्यायामपि अद्वैत वेदान्तस्य उपयोगिता वर्तते एव, स्वीकार्यमेव तत्। महोदय, भवत्या योगस्य विषये तस्य सारतत्व विषये शोधकार्यं कृतम्। अहं ज्ञातुम् इच्छामि यत् योगस्य प्राचीनतमः ग्रन्थः कः, अपि च योगस्य यद् वर्तमान स्वरूपम् अस्ति यथा आसनानि प्राणायामादयः एतेषां विषये कस्मिन् ग्रन्थे विस्तरेण उल्लेखः विद्यते? मया योग विषये शोधकार्यद्वयं चेष्टितं। तत्र एकः ग्रन्थः अस्ति दि क्विंटेसेन्स ऑफ योगा, तत्र सह प्रणेता अस्ति डॉक्टर राजेश्वर मुखोपाध्याय महाभाग। अपरश्च ग्रन्थः द रिफ्लेक्शन ऑफ योगा इन द प्रिंसिपल उपनिषद्स वॉल्यूम 1। तत्र ईशकेन ऐतरेय प्रश्न उपनिषदाम् आंग्ल भाषा सहितं व्याख्यानं दृश्यते। योग विषये सम्यकेव प्रथमं योगशास्त्रं पातंजल योगसूत्रमेव। अधुना प्राप्तेषु योगशास्त्रीय ग्रन्थेषु प्राचीनतममेव पातंजल योगसूत्रम् एव इति न संशय। परन्तु योगस्य बीजं वैदिक साहित्यादेव उपलभ्यते। मम ग्रन्थे द रिफ्लेक्शन ऑफ योगा इन द प्रिंसिपल उपनिषद्स तत्र एव मुख्यासु उपनिषत्सु योगस्य सूत्रं यथा उपलभ्यते तस्य एव मननं क्रियते अस्मिन् ग्रन्थे। अतः योगस्य बीजम् अतीव प्राचीनमेव। यतः कौटिल्य अर्थशास्त्रे दृश्यते तत्र आण्णिक्षिकी विद्या विषये यदा उच्यते तत्र उच्यते सांख्यं योग लोकयतं च इति आण्णिक्षिकी। अतः योगशास्त्रस्य प्राचीनत्वं सम्यक् एव अनुभूयते अस्माभिः। परन्तु पातंजल योगसूत्रं किञ्चित् उत्तरकाले एव रचितं। तत्तु अवश्यमेव शास्त्रेषु प्राचीनतमम् एव। तत्र प्राणायामादि विषये योग ग्रन्था उपलभ्यते। हठयोग प्रदीपिका स्वात्मारामकृता हठयोग प्रदीपिका, घेरण्ड संहिता, घेरण्डाचार्य कथिता घेरण्ड संहिता अपि वर्तते। तत्र व्यायाम प्राणायाम इत्यादि विषयेषु सम्यक् ज्ञानम् उपलभ्यते। इत्युक्ते जनसामान्यः यदि कोऽपि मूलं द्रष्टुमिच्छति चेत् कः ग्रन्थः तेन? हठप्रदीपिका अत्यंत सरल ग्रन्थ। तस्य संस्कृत भाषा अतीव सरला। महोदय,
भवत्या अस्मत् कार्यक्रमाय समयः कल्पितः तदर्थं भूरिशः धन्यवादः। नमो नमः। नमो नमः। अनुगृहीताः। शोभनः साक्षात्कारः। ससंस्कृतं शास्त्रतत्त्वश्रवणं तु नूनम् अभिप्रेरयेत् सर्वान्।